श्रीमद्वेदान्तदेशिक दिनचर्या स्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजयध्वजम् विश्वामित्रकुलोद्भूतम् वरदार्यमहम् भजे। काञ्चीपुरी यस्य हि जन्मभूमिः विहारभूर्वेङ्कटभूधरेन्द्रः वासस्थली रङ्गपुरी तमीड्यम् श्रीवेङ्कटेशम् गुरुमाश्रयामः। सम्भावना यस्य हि कालकूटः सभाभुजङ्गी कुणपम् तरुण्यः स्याद्रौरवम् राजगृहम् सजीयात् चिरम् गुरुर्वेङ्कटनाथ नामा। यः प्रातरभ्येत्य हरिम् शुचीनि द्रव्याण्युपादाय शुचिः कृतेज्यः स्वाध्याययुक्तो निशियोगरूपाम् निद्राम् समारोहति तम् नतास्मः। या मे तुरीये यतवाग्रजन्याः विहाय शय्याम् विहिताङ्घ्रिशुद्धिः योऽत्यादरेणास्थितयोगशेषः तम् वेङ्कटेशम् गुरुमाश्रयामः। ततोऽनुसन्धाय ततिम् गुरूणाम् तञ्चापि देवम् रमणम् रमायाः तत्कालयोग्यानि तथा विधानि हृद्यानि पद्यानि पठन्तमीडे उत्थाय गेहात् उपगम्य रम्याम् कवेरकन्याम् कलिताङ्घ्रिशुद्धिः ततो विशोध्याप्सु निमज्य शुभ्रम् वस्त्रम् वसानम् तमहम् स्मरामि। धृत्वोर्ध्वपुण्ड्राणि सरोजबीजमालामवन्द्याम् समुपास्य सन्ध्याम् सावित्रमीशम् सवितुस्त्वथर्चा स्तुवन्तमेकाग्रधिया स्तुवेतम्। ततः स पौर्वाह्निकनित्यकर्म निर्वर्त्य नित्येष्टनिवृत्तिमार्गः श्रीरङ्गधामोपसमेत्य सेवा क्रमेण रङ्गेश्वरपादमूलम् प्राबोधिकीभिः प्रतिबोध्य गीर्भिः प्रसाद्य तद्गद्यमुखैः प्रबन्धैः आशास्य तन्मङ्गलमाप्तवाक्यैः आपादचूडम् कलयन्तमीडे। तीर्थप्रसादादिकमत्र लब्ध्वा विज्ञाप्य देवाय ततो विसृष्टः शनैरुपेत्याश्रमकल्पमात्मगृहम् सुखासीनमहम् स्मरामि। व्याख्यानशालामुपगम्य चाथो शिष्याननन्यान् श्रवणाभिमुख्यान् सङ्ग्राहयन्तम् सकलानि तन्त्राणि अतन्द्रितम् तम् गुरुमाश्रयेऽहम्। ताः संस्कृतद्रामिडद्दिव्यसूक्तीः प्रसन्नगम्भीरतया प्रसिद्धाः तत्तदृचिभ्यस्तनया विशेषम् प्रणौमि दान्तम् प्रतिपादयन्तम्। शिष्यैरुपादानपरैरनन्यैः समर्पितम् भक्तिपुरःसरम् यत् तेनैव शुद्धेन यथोदितेन तुष्यन्तमीडे तुषतुल्यरुक्मम्। इत्थम् ह्युपादाय च शास्त्रशिक्षाम् ताम् चाप्युपादानपदे निवेश्य माध्याह्निकम् कर्म समाप्य पश्चात् वन्दे यजन्तम् वरदम् सदारम्।
अतस्करग्राह्यपवित्रपात्रैः अनिन्द्रियोन्मादकरैर्हविर्भिः आराध्य देवम् कमलासहायम् आराधयेतम् विहितानुयागम् यामे चतुर्थे निहतारिवर्गम् प्रबन्धनिर्माणविलोकनाद्यैः तथा पुराणाद्यवलोकनैश्च कालम् क्षिपन्तम् कलये गुरुम् तम् सायन्तनम् कर्म समाप्य पश्चात् समेत्य च श्रीवरदाह्वयस्य सहान्तरङ्गैः कुलदैवतस्य समीपमारात् प्रणतम् स्मरामि आशास्य तन्मङ्गलमच्युतस्य तत्तत्प्रबन्धैश्च तदीयपङ्क्तिम् स्तुत्वैकतानम् प्रतिगृह्य तीर्थप्रसादमेनम् कृतकृत्यमीडे अथान्तरङ्गैरुपदेवगेहम् अध्यास्य पीठम् सरसैर्वचोभिः तेषाम् सुसूक्ष्मार्थविशेषशिक्षाम् कुर्वाणमीडीमहि वेङ्कटेशम् शिष्याननुज्ञाप्य सुसूक्ष्मबुद्धीन् कृतप्रणामान् कृपया गृहेभ्यः अध्यास्य शुद्धम् शयनीयमत्र योगाय सन्नद्धमहम् स्मरामि हृत्पुण्डरीके वरदम् सदारम् निवेश्य तत्पादसरोजयुग्मे आबद्धचित्तम् सुसुखम् शयानम् आराधये देशिकमस्मदीयम् योगस्वरूपामनुभूय निद्राम् यामे तुरीये प्रतिबुध्यभूयः स्वस्वामि भावाकलनात्मयोगम् भजे भजन्तम् गुरुवेङ्कटेशम् इत्येवमेतामिह सर्वतन्त्र स्वतन्त्रवेदान्तगुरूत्तमस्य नित्याभिजप्याम् शुभनित्यचर्याम् जपन्ति ये ते दुरितम् तरन्ति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमद्वेदान्तदेशिक दिनचर्यास्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजयध्वजम् विश्वामित्रकुलोद्भूतम् वरदार्यमहम् भजे। काञ्चीपुरी यस्य हि जन्मभूमिः विहारभूर्वेङ्कटभूधरेन्द्रः वासस्थली रङ्गपुरीतमीड्यम् श्रीवेङ्कटेशम् गुरुमाश्रयामः। सम्भावना यस्य हि कालकूटः सभाभुजङ्गी कुणपम् तरुण्यः स्याद्रौरवम् राजगृहम् सजीयात् चिरम् गुरुर्वेङ्कटनाथ नामा। यः प्रातरभ्येत्य हरिम् शुचीनि द्रव्याण्युपादाय शुचिः कृतेज्यः स्वाध्याययुक्तो निशियोगरूपाम् निद्राम् समारोहति तम् नतास्मः। यामे तुरीये यतवाग्रजन्याः विहाय शय्याम् विहिताङ्घ्रिशुद्धिः योऽत्यादरेणास्थितयोगशेषः तम् वेङ्कटेशम् गुरुमाश्रयामः। ततोऽनुसन्धाय ततिम् गुरूणाम्
तञ्चापि देवं रमणं रमायाः तत्कालयोग्यानि तथा विधानि हृद्यानि पद्यानि पठन्तमीडे उत्थाय गेहात् उपगम्य रम्याम् कवेरकन्याम् कलिताङ्घ्रिशुद्धिः ततो विशोध्याप्सु निमज्य शुभ्रम् वस्त्रम् वसानम् तमहं स्मरामि धृत्वोर्ध्वपुण्ड्राणि सरोजबीजमालामवन्द्याम् समुपास्य सन्ध्याम् सावित्रमीशम् सवितुस्त्वथर्चा स्तुवन्तमेकाग्रधिया स्तुवेतम् ततः स पौर्वाह्निकनित्यकर्म निर्वर्त्य नित्येष्टनिवृत्तिमार्गः श्रीरङ्गधामोपसमेत्य सेवा क्रमेण रङ्गेश्वरपादमूलम् प्राबोधिकीभिः प्रतिबोध्य गीर्भिः प्रसाद्य तद्गद्यमुखैः प्रबन्धैः आशास्य तन्मङ्गलमाप्तवाक्यैः आपादचूडम् कलयन्तमीडे तीर्थप्रसादादिकमत्र लब्ध्वा विज्ञाप्य देवाय ततो विसृष्टः शनैरुपेत्याश्रमकल्पमात्मगृहम् सुखासीनमहं स्मरामि व्याख्यानशालामुपगम्य चाथो शिष्याननन्यान् श्रवणाभिमुख्यान् सङ्ग्राहयन्तम् सकलानि तन्त्राणि अतन्द्रितम् तम् गुरुमाश्रयेऽहम् ताः संस्कृतद्रामिडद्दिव्यसूक्तीः प्रसन्नगम्भीरतया प्रसिद्धाः तत्तदृचिभ्यस्तनया विशेषम् प्रणौमि दान्तम् प्रतिपादयन्तम् शिष्यैरुपादानपरैरनन्यैः समर्पितम् भक्तिपुरःसरम् यत् तेनैव शुद्धेन यथोदितेन तुष्यन्तमीडे तुषतुल्यरुक्मम् इत्थम् ह्युपादाय च शास्त्रशिक्षाम् ताम् चाप्युपादानपदे निवेश्य माध्याह्निकम् कर्म समाप्य पश्चात् वन्दे यजन्तम् वरदम् सदारम् अतस्करग्राह्य पवित्रपात्रैः अनिन्द्रियोन्मादकरैर्हविर्भिः आराध्य देवम् कमलासहायम् आराधयेतम् विहितानुयागम् यामे चतुर्थे निहतारिवर्गम् प्रबन्धनिर्माणविलोकनाद्यैः तथा पुराणाद्यवलोकनैश्च कालम् क्षिपन्तम् कलये गुरुम् तम् सायन्तनम् कर्म समाप्य पश्चात् समेत्य च श्रीवरदाह्वयस्य सहान्तरङ्गैः कुलदैवतस्य समीपमारात् प्रणतम् स्मरामि आशास्य तन्मङ्गलमच्युतस्य तत्तत्प्रबन्धैश्च तदीयपङ्क्तिम् स्तुत्वैकतानम् प्रतिगृह्य तीर्थप्रसादमेनम् कृतकृत्यमीडे अथान्तरङ्गैरुपदेव गेहम् अध्यास्य पीठम् सरसैर्वचोभिः तेषाम् सुसूक्ष्मार्थविशेषशिक्षाम् कुर्वाणमीडीमहि वेङ्कटेशम् शिष्याननुज्ञाप्य सुसूक्ष्मबुद्धीन् कृतप्रणामान् कृपया गृहेभ्यः अध्यास्य शुद्धम् शयनीयमत्र योगाय सन्नद्धमहम् स्मरामि हृत्पुण्डरीके वरदम् सदारम् निवेश्य तत्पादसरोजयुग्मे
आबद्धचित्तम् सुसुखम् शयानम् आराधये देशिकमस्मदीयम् योगस्वरूपामनुभूय निद्राम् यामे तुरीये प्रतिबुध्य भूयः स्वस्वामि भावाकलनात्मयोगम् भजे भजन्तम् गुरुवेङ्कटेशम् इत्येवमेतामिह सर्वतन्त्र स्वतन्त्र वेदान्त गुरूत्तमस्य नित्याभिजप्याम् शुभनित्यचर्याम् जपन्ति ये ते दुरितम् तरन्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्त गुरवे नमः। श्रीमद्वेदान्त देशिक दिनचर्या स्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजयध्वजम् विश्वामित्रकुलोद्भूतम् वरदार्यमहम् भजे। काञ्चीपुरी यस्य हि जन्मभूमिः विहारभूर्वेङ्कटभूधरेन्द्रः वासस्थली रङ्गपुरीतमीड्यम् श्रीवेङ्कटेशम् गुरुमाश्रयामः। सम्भावना यस्य हि कालकूटः सभाभुजङ्गी कुणपम् तरुण्यः स्याद्रौरवम् राजगृहम् सजीयात् चिरम् गुरुर्वेङ्कटनाथ नामा। यः प्रातरभ्येत्य हरिम् शुचीनि द्रव्याण्युपादाय शुचिः कृतेज्यः स्वाध्याययुक्तो निशियोगरूपाम् निद्राम् समारोहति तम् नतास्मः। यामे तुरीये यतवाग्रजन्याः विहाय शय्याम् विहिताङ्घ्रिशुद्धिः योऽत्यादरेणास्थितयोगशेषः तम् वेङ्कटेशम् गुरुमाश्रयामः। ततोऽनुसन्धाय ततिम् गुरूणाम् तञ्चापि देवम् रमणम् रमायाः तत्कालयोग्यानि तथा विधानि हृद्यानि पद्यानि पठन्तमीडे उत्थाय गेहात् उपगम्य रम्याम् कवेरकन्याम् कलिताङ्घ्रिशुद्धिः ततो विशोध्याप्सु निमज्य शुभ्रम् वस्त्रम् वसानम् तमहम् स्मरामि। धृत्वोर्ध्वपुण्ड्राणि सरोजबीजमालामवन्द्याम् समुपास्य सन्ध्याम् सावित्रमीशम् सवितुस्त्वथर्चा स्तुवन्तमेकाग्रधिया स्तुवेतम्। ततः स पौर्वाह्निकनित्यकर्म निर्वर्त्य नित्येष्टनिवृत्तिमार्गः श्रीरङ्गधामोपसमेत्य सेवा क्रमेण रङ्गेश्वरपादमूलम् प्राबोधिकीभिः प्रतिबोध्य गीर्भिः प्रसाद्य तद्गद्यमुखैः प्रबन्धैः आशास्य तन्मङ्गलमाप्तवाक्यैः आपादचूडम् कलयन्तमीडे। तीर्थप्रसादादिकमत्र लब्ध्वा विज्ञाप्य देवाय ततो विसृष्टः शनैरुपेत्याश्रमकल्पमात्मगृहम् सुखासीनमहम् स्मरामि। व्याख्यानशालामुपगम्य चाथो शिष्याननन्यान् श्रवणाभिमुख्यान् सङ्ग्राहयन्तम् सकलानि तन्त्राणि
अतन्द्रितम् तम् गुरुमाश्रयेऽहम् ताः संस्कृतद्रामिडद्दिव्यसूक्तीः प्रसन्नगम्भीरतया प्रसिद्धाः तत्तद्रुचिभ्यस्तनया विशेषम् प्रणौमि दान्तम् प्रतिपादयन्तम् शिष्यैरुपादानपरैरनन्यैः समर्पितम् भक्तिपुरःसरम् यत् तेनैव शुद्धेन यथोदितेन तुष्यन्तमीडे तुषतुल्यरुक्मम् इत्थम् ह्युपादाय च शास्त्रशिक्षाम् ताम् चाप्युपादानपदे निवेश्य माध्याह्निकम् कर्म समाप्य पश्चात् वन्दे यजन्तम् वरदम् सदारम् अतस्करग्राह्य पवित्रपात्रैः अनिन्द्रियोन्मादकरैर्हविर्भिः आराध्य देवम् कमलासहायम् आराधयेतम् विहितानुयागम् यामे चतुर्थे निहतारिवर्गम् प्रबन्धनिर्माणविलोकनाद्यैः तथा पुराणाद्यवलोकनैश्च कालम् क्षिपन्तम् कलये गुरुम् तम् सायन्तनम् कर्म समाप्य पश्चात् समेत्य च श्रीवरदाह्वयस्य सहान्तरङ्गैः कुलदैवतस्य समीपमारात् प्रणतम् स्मरामि आशास्य तन्मङ्गलमच्युतस्य तत्तत्प्रबन्धैश्च तदीयपङ्क्तिम् स्तुत्वैकतानम् प्रतिगृह्य तीर्थप्रसादमेनम् कृतकृत्यमीडे अथान्तरङ्गैरुपदेवगेहम् अध्यास्य पीठम् सरसैर्वचोभिः तेषाम् सुसूक्ष्मार्थविशेषशिक्षाम् कुर्वाणमीडीमहि वेङ्कटेशम् शिष्याननुज्ञाप्य सुसूक्ष्मबुद्धीन् कृतप्रणामान् कृपया गृहेभ्यः अध्यास्य शुद्धम् शयनीयमत्र योगाय सन्नद्धमहम् स्मरामि हृत्पुण्डरीके वरदम् सदारम् निवेश्य तत्पादसरोजयुग्मे आबद्धचित्तम् सुसुखम् शयानम् आराधये देशिकमस्मदीयम् योगस्वरूपामनुभूय निद्राम् यामे तुरीये प्रतिबुध्य भूयः स्वस्वामिभावाकलनात्मयोगम् भजे भजन्तम् गुरुवेङ्कटेशम् इत्येवमेतामिह सर्वतन्त्र स्वतन्त्रवेदान्तगुरूत्तमस्य नित्याभिजप्याम् शुभनित्यचर्याम् जपन्ति ये ते दुरितम् तरन्ति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।